अंतिम सोपाने वयं वर्तामहे। समापन समारोहः इदानीं जायमानः अस्ति। अस्याः सभायाः सभाध्यक्षाः भवन्ति आचार्याः हंसदर्जावर्याः। तान् प्रार्थये कृपया मंचम् अलङ्कुर्वन्तु इति। एवमेव अस्यां सभायां विशिष्टं व्याख्यानं करिष्यन्ति आचार्याः उमाकान्तभट्टवर्याः। तानपि प्रार्थये कृपया मंचम् अलङ्कुर्वन्तु इति। एवं परिसरस्य अस्य प्राचार्यचराः वर्तन्ते आचार्याः राधावर्याः। ताः प्रार्थ्यन्ते कृपया मंचम् अलङ्कुर्वन्तु इति। एवं साहित्य विद्याशाखायाः समन्वयकाः वर्तन्ते आचार्याः राघवेन्द्रभट्टाः। तेपि सभाम् अलङ्कुर्वन्तु इति प्रार्थये। अध्यक्षाणाम् अनुमत्या कार्यक्रमस्य आरम्भः भविष्यति। आदौ वैदिक प्रार्थनां करोति अमोघवर्षः। तम् आह्वये। ओम श्री गुरुभ्यो नमः। हरिः ओम। संसमिध्युवसे वृषन्नग्ने विश्वान्यर्य इलस्पदे समिध्यसे सनो वसून्याभरा संगच्छध्वं संवदध्वं वो मनांसि जानतां देवा भागं यथा भागे सन्नाना उपासते समानो मन्त्रः समितिः समाने समानं मनः सह चित्तमेषां समानं मन्त्रमभिमन्त्र एव समानेन वो हविषा आजुहोमि समानेव आको समाना हृदयानि वः समानमस्तु वो मनो यथा वस्सु सहासते। ओम स्वस्ति। अमोघवर्षाय धन्यवादः। इदानीं लौकिकी प्रार्थनां करोति श्रीवत्सः। सरस्वती नमोस्तुते शारदे विद्याप्रदे सरस्वती नमोस्तुते शारदे विद्याप्रदे सरस्वती नमोस्तुते शारदे विद्याप्रदे सरस्वती नमोस्तुते। करधृत वीणा पुस्तक करधृत वीणा पुस्तक करधृत वीणा पुस्तक करधृत वीणा पुस्तक वरमणिमालालंकृत करधृत वीणा पुस्तक वरमणिमालालंकृत सरस्वती नमोस्तुते शारदे विद्याप्रदे सरस्वती नमोस्तुते। नरहरिनुत विधिलालित वरमणियुत कंबुकळे सुरसेवित पदयुगळे सुरसेवित पदयुगळे सुरसेवित पदयुगळे सुधाकर समधवळे सुरसेवित पदयुगळे सुधाकर समधवळे
स्वती नमोस्तुते शारदे विद्याप्रदे सरस्वती नमोस्तुते श्रीवत्साय धन्यवादः। इदानीम् आगतानां सर्वेषां परिचयपूर्वकं स्वागतं व्याहरन्ति साहित्यविद्याशाखायाः समन्वयकाः आचार्याः राघवेन्द्रभट्टाः। तान् तदर्थं प्रार्थये। हयाटाख्वटसिंहाटा जाटगोटा सशक्तयः खाटपाटसरोजाट खाटपाटसरोटाट वारणाट अवन्तुनः। रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीतायाः पतये नमः। श्रीगुरुभ्यो नमः। अपवर्गान्तो हि सर्वोऽप्युद्यमः धान्यान्तः इव कर्षणव्यापारः। अद्य दिनद्वयं यावत् संगोष्ठ्यां साहित्यविद्यायाः साहित्ये प्रतिपादितानां तत्त्वानां नवनीतानाम् अनुसंधानं विहितं। नीतम् उन्नीतं नवनीतं काव्य नवनीतं रामायण महाभारत रघुवंश कुमारसंभव किरातार्जुनीय पांडव राघवीय राघव पांडवीयादि बहुविधानां काव्यानां स्पर्शः काव्ये प्रतिपादितानाम् उपदिष्टानाम् अंशानां विमर्शः कवेः हृदयं किम् इति परिशीलनं तथा रसास्वादतया काव्यानां समग्र स्वरूपचिन्तनम् इति विभिन्नेषु विषयेषु विद्वद्भिः व्याख्यानानि विहितानि 20 व्याख्यानानि विहितानि। विभिन्नाः दृष्टयः अस्माभिः सम्प्राप्ताः। एकं काव्यं कथम् अवलोकनीयं, रसास्वाददृष्ट्या कथम् अवलोकनीयं, कविहृदयं किमस्ति, उपदेशदृष्ट्या उपदिष्टं तत्त्वं किम्, उपदेशदृष्ट्या काव्यं कथम् अवलोकनीयं, व्युत्पत्तिदृष्ट्या काव्यं कथम् अवलोकनीयं, विद्यमानानां तत्त्वानाम् आधुनिकैः तन्त्रैः किं सुलभतया प्राप्तौ उपायाः के, पुनः आधुनिक अर्थशास्त्राणाम् अपि अस्माकं साहित्ये दृष्टिः समावेशः कथमस्ति इति एतावत्सु विषयेषु एतावतीषु धारासु काचित् दृष्टिः संगोष्ठ्या अनया लब्धा वर्तते। वस्तुतः इदमेव मुख्यं लक्ष्यम् एतादृशसंगोष्ठ्याः। केवलं संख्यात्मक दृष्ट्या 25 पत्राणि संजातानि, राष्ट्रीय संगोष्ठी संपन्ना, आगताः गताः, बिल समर्पितम्। एतावता संगोष्ठ्याः चारितार्थ्यं न भवति इति मन्महे वयम्। विदुषां व्याख्यानश्रवणेन विदुषाम् आचारः अपि तत्र प्रकाशितो भवति। अत्र आगतानां विदुषां व्याख्यानश्रवणकाले एतैः विद्वद्भिः कथं
विषयाः शास्त्रग्रन्थाः काव्यानि अवलोकितानि अध्येतानि बाल्यकाले इत्यपि कश्चन प्रश्नः मनसि आयाति तदुत्तरस्य अनुसन्धानम् एव अस्माकम् अध्ययनं भवति। स एव मार्गः, अस्माकं स एव मार्गः। अतः नानाविधप्रयोजनानि सङ्गोष्ठ्यां भवन्ति। अत्र तादृशसङ्गोष्ठ्याः अवभृतस्नानकालः नाम ज्ञानसत्रस्यास्य अवभृतस्नानकालः अयं समागतः वर्तते। एतस्य ज्ञानसत्रस्य अवभृतात्मकस्य सम्पूर्तिसत्रस्य अभ्यागताः सन्ति आचार्याः उमाकान्तभट्टवर्याः। एतत् शब्दश्रवणमात्रेणैव यथा ताण्डव नर्तनं विलोक्य हरगणः पार्वतीसहितः रोमाञ्चितो भवति तथा उमाकान्तभट्टः इति नामश्रवणमात्रेणैव बहोः कालात् भारतवर्षे विदुषां पुनः विद्वद्बुभुत्सूनाञ्च रोमहर्षो जायते। तादृशाः आचार्याः इमे भवन्ति। यत्किमपि कथयन्ति तत्त्वं तत् उपदेशात्मकं भवति। आचार्याः मेलुकोटे सर्वकारीय महाविद्यालये न्यायप्राध्यापकाः प्राचार्याश्च भूत्वा बहून् विदुष्य कुर्वन् अभूत तद्भावे च्युः। नाम ढा एव आसन् बहवः, ढा इत्युक्ते ज्ञायते, अतः अभूत तद्भावे क्रियते। तान् विदुषः अकुर्वन्। एतेषां श्रवणमात्रेण कश्चन मार्गः छात्रेण सामान्येनापि लभ्यते। अतः इमे विद्वांसः अत्र अस्माभिः अद्य सम्प्राप्ताः इति भागधेयम् अस्माकं भवति। हिस्टोरि न कथयन्ति, यत्किमपि कथयन्ति हिस् स्टोरी तदेव कथयन्ति। नाम प्राचीनं प्रसङ्गम् उदाहृत्य एव सप्रमाणं निरूपयन्ति विषयं। नैयायिकाः, वेदान्तिनः, विविध दर्शनज्ञाः, आलङ्कारिकाः, सुकवयः इमे भवन्ति। पूर्वकाले शास्त्राणि गले भवन्ति स्म, सम्प्रति गूगले भवन्ति शास्त्राणि। किन्तु अपवादभूताः सन्ति आचार्याः। शास्त्राणि एतेषां गले भवन्ति, एते आचार्याः गूगले भवन्ति। यूट्यूब् मध्ये उमाकान्तभट्टाः इति इदानीमपि दर्शयन्तु। सहस्रशः पुटानि एतेषां कृते गूगल मध्ये संरक्षितानि सन्ति। एते विपश्चिदपश्चिमाः आचार्याः, एतेषाम् आचार्याणां तिस्रः पत्न्यः। कथं भो, अहमेव न जानामि इति चिन्तयन्तः सन्ति। एका पत्नी भवति काणादी इति, तस्याः नाम काणादी इति। न्यायविदः आचार्याः, कणादशास्त्रज्ञाः। अपरा भवति कविता इति। तृतीया भवति कला इति। यक्षगान कलायाम् अंगुलिमेयेषु अन्यतमाः भवन्ति मे आचार्याः। अहं किञ्चित् अधिकमेव समयं गृह्णामि, यतोहि भवन्तः एते स्वागतमेव बहु कुर्वन्ति इति न चिन्तयेयुः। एतान् दृष्ट्वा एव एतद् दर्शनमेव माम् एवं मुखरीकरोति। अतः एते एका किं न्यायगङ्गा, अपरा भवति काव्यगङ्गा, तृतीया भवति कलागङ्गा।
एवं त्रिवेणी संगमः गंगात्रय संगमः अत्र एतेषु द्रष्टुं शक्यते। बहुकालात् साहित्योपदेशः इत्युक्ते किम् इत्युक्ते एतेषां तालमद्दले प्रकारे वयं यदि पश्यामः तद् ज्ञायते। आचार्याः साक्षात् दशरथाः इत्येव वक्तव्यं, सर्वत्र एतेषां गतिः। तर्हि पत्नीत्रयम् इदानीम् अन्वितं भवति, पुत्राः अपि तर्हि चत्वारः भवेयुः खलु। रामनिर्याणे आचार्याः रामरूपाः भवन्ति, पादुका प्रदाने आचार्याः भरतरूपाः भवन्ति, लवकुश युद्धप्रसंगे आचार्याः शत्रुघ्नरूपाः भवन्ति, पुनः पंचवटी इत्यादिषु लक्ष्मणस्वरूपाः। एवं पुत्राः अपि सन्ति, एतेषु चत्वारः पुत्राः अपि सन्ति। एवं रामायण भागवत महाभारतादि कथामाश्रित्य काव्यमाश्रित्य इमे लोके तत्कलामाध्यमेन कथं सर्वान् सन्मार्गे आनयन्ति इति इदं महदाश्चर्यं भवति। एतादृशाः तत्तादृशाः महारः एतान् विदुषः आचार्यान् वयं सर्वे करताडनपुरस्सरं स्वागतीकुर्मः। स्वागतम् एतेभ्यः व्याहरामः। निवेदयामि निदेशकान् पुष्पगुच्छं प्रदाय स्वागतं व्याहरन्तु इति। परिसरस्य अस्माकं निदेशकाः आचार्याः हंसधर झावर्याः रामभक्ताः सदा रामपरायणाः आचार्याः इमे भवन्ति। रामध्यानसमयः अयं भवति। यश्च रामं न पश्येत् यञ्च रामो न पश्यति ता उभावपि लोके गर्हणीयो इति कश्चित् कविः वदति। रामभक्तानाम् अवलोकनेनापि रामध्यानं विधेयं राममार्गे गन्तव्यमिति काचित् प्रेरणा लभ्यते। हंसधर झावर्यान् अस्माकं निदेशकान् यदा पश्यामः तैः सह सम्भाषणं कुर्मः सत्वगुणः जागर्ति। तादृशाः आचार्याः निदेशकपदम् अलङ्कुर्वाणाः नवे तस्मिन् महीपाले सर्वं नवमिवाभवत्। इदमिदानीम् आगताः अपि नूतनं चिन्तनं कुर्वन्तः परिसरस्य वृद्धये यतन्ते। तान् आचार्यान् वयं स्वागतवचसा तोषयामः। एतस्य सत्रस्य आध्यक्षं वहतः तान् आचार्यान् पुष्पगुच्छं प्रदाय स्वागतं व्याहरन्तु तेभ्यः इति अहं संगोष्ठ्याः संयोजकान् डॉक्टर विनय कुमार कोम्पेल्लिवर्यान् निवेदये। आचार्याः राधा यस् वर्याः अल्पकालमेव अत्र प्राचार्यपदे आसन्। तथापि मैल् स्टोन् इत्युच्यते। सर्वाः महोदयाः स्मरन्ति अद्यापि। ताः अपि परिसरं स्मरन्ति। अयं विशेषः। निवृत्तेः परं विश्रान्तिकाले सिंहावलोकन समयः तथा न भवति। तथापि आचार्याः प्रतिदिनं प्रायः अहं चिन्तयामि तादृशम् एकमपि दिनं नास्ति ताः शृङ्गगिरौ स्थित्वा ततः परं विश्रान्तिं स्वीकुर्वाणाः सन्ति। तदेतस्मिन् काले तादृशम् एकं दिनं नास्ति
यस्मिन् दिने आचार्याः शृङ्गगिरिपरिसरं न स्मृतवत्यः। तादृशरीत्या अदृष्टे दर्शनोत्कण्ठा दृष्टे विच्छेदभीरुता इति भावः आचार्याणां शृङ्गगिरिपरिसरविषये अस्माकमपि एतासाम् आचार्याणां विषये तादृशी एव स्थितिः। अतः संयोगवशात् आचार्याः अस्माभिः सम्प्राप्ताः अत्र सभायां विराजन्ते। ताभ्यः अपि वयं स्वागतं व्याहरामः। पुष्पगुच्छं प्रदाय संयोजकान् निर्देशकान् अहं निवेदये पुष्पगुच्छं प्रददतु इति। उद्घाटनसत्रे एका दृष्टिः लब्धा। रामायणादिषु उक्तानां गुणानां लौकिकानां प्रति सुलभतया संग्रहेण नारदेन उक्ताः गुणाः, विश्वामित्रेण उक्ताः गुणाः, दशरथेन उक्ताः गुणाः इति साफ्ट् कापी मध्ये एव लौकिकः झटिति तत् सर्च् कृत्वा अन्वेषणं कृत्वा लब्धुम् उपायः कः इति एका दृष्टिः। समाजोपयोगः तत्रापि अस्ति। समग्रकाव्यानामपि एवं कर्तुं शक्यते इति काचित् दृष्टिः लब्धा अस्ति। मंगलूरु विश्वविद्यालयस्य प्रतिनिधित्वेन आचार्याः समागताः। अस्माकं मित्रमणयः पद्मनाभमराठेवर्याः अन्यां काञ्चन नूतनां दृष्टिम् अत्र उत्पादितवन्तः। इकनामिकल स्टडी भारतीय काव्यवाङ्मयं वयं यदि आधुनिक अर्थशास्त्रदृष्ट्यापि यदि परिशीलयामः, अर्थशास्त्रद्वारा एव इकोनॉमी निर्णयः भवति जगति, तर्हि काव्यानामपि एतादृशी दृष्टिः आसीत् इति ज्ञानेन तथा वक्तुं यदि वयं समर्थाः भवेम, छात्राः समर्थाः यदि भविष्यन्ति, तर्हि आधुनिक अर्थशास्त्रीय क्षेत्रेषु अपि एतेषाम् अवसरः भूयान् भवति इति काचित् विलक्षणा दृष्टिः सम्प्राप्ता अस्ति। काव्येषु नानाविध विषयान् उपस्थापयितुं विद्वांसः समागताः सन्ति। तेषां तेपि अत्र इदानीम् अवभृतकाले स्नानकाले स्नातकाः भवितुम् अत्र समागताः। तेभ्यः अपि स्वागतम्। अस्माकं टेक्निकल वीशवर्याः संयुक्तावर्याः अहर्निशं यतमानाः स्मार्ट ऑफ दिस सेमिनार, स्मार्टनेस ऑफ दिस सेमिनार तत् कुर्वन्तः सन्ति। नो चेत् संगोष्ठी प्रकोष्ठे एव संगोष्ठी लीना भवति। इदानीं विश्वव्यापिनी संगोष्ठीं कृतवन्तः ते एषा गंगा ज्ञानगंगा यदि समुद्रान्तं गच्छति इत्युक्ते दीर्घकालव्यापिनी भवति तर्हि साफल्यम्। छात्राः तदर्थं दीक्षिताः सन्ति अस्मिन् ज्ञानसत्रे। अत्र किञ्चित् नवनीतं प्राप्य संशोधनं वा विशिष्टमध्ययनं वा उक्तेषु विषयेषु दृष्टिं प्राप्य कुर्वन्ति चेदेव लाभः। भवन्तः आगताः दिनद्वयं श्रुतवन्तः, संगोष्ठ्याः उत्साहं वर्धितवन्तः। संगोष्ठ्याः सञ्चालनम् इत्युक्ते अद्यत्वे दुश्शकं। पूर्वं तु प्रमाणपत्रं वा लभ्यते इति बहवः अहं पूर्विकयः आगच्छन्ति स्म। इदानीं संगोष्ठीनां बाहुल्यात् विदुषाम् आगमनं दुर्लभमस्ति। तथापि संग्रहं कृतवन्तः। संगोष्ठीं सुचारुरूपेण सञ्चालयितुं स्वसामर्थ्येन मनोयोगेन आचार्यः विनयकुमार कोम्पल्लिवर्याः, डॉक्टर श्रीकरवर्यः एतावपि अत्र सम्मिलितौ। अन्येपि समागताः सन्ति बान्धवाः, साहित्यबान्धवाः, साहित्यामृतवर्षिणः। सर्वान् भवतः एकेन वाक्येन स्वागत वचसा तोषयित्वा सन्तोष्य विरमामि। धन्यवादः। संगोष्ठ्याः सफलता जाता वर्तते।
इत्यस्य एकं कारणमस्ति अस्माकं पृष्ठभागे आचार्याः राघवेन्द्रभट्टाः वर्तन्ते इति। प्रत्येकस्मिन् पदे मार्गदर्शनं कृत्वा एवं कर्तव्यम् एवं न कर्तव्यम् इत्यादि उद्बोधनं कृत्वा सफलतायाः कारणीभूताः वर्तन्ते इमे आचार्याः। तेषां कृते अहमेव पुष्पगुच्छं प्रदाय स्वागतं व्याहरामि। येषां जिह्वायां सरस्वती नृत्यति येषां वाक्यानि श्रोतुं जनाः अहमहमिकया आगमिष्यन्ति तत्तादृशाः वर्तन्ते सरस्वतीपुत्राः आचार्याः उमाकान्तभट्टवर्याः। तान् अहं प्रार्थये स्वव्याख्यानेन अस्मान् अनुगृह्णन्तु इति। तत्रैव तद् यदिन्द्रियाणां विषयत्वमेति लोकेषु यत्तत्त्वमतीन्द्रियं च कृत्स्रस्य तस्य प्रतिपत्तिहेतुः वाग्देवता सा मयि सन्निधत्ताम्। अस्य सदसः अध्यक्षाः मान्याः हंसध्वजा महाभागाः एवं मञ्चम् अधितिष्ठन्त्यः राधाजी महोदयाः एतावन्तं कालं मां प्रशस्य आययन्तः सन्ति इमे राघवेन्द्रभट्टमहोदयाः। अतः तानपि सम्बोध्य किञ्चिदिव अहं वक्तुकामोऽस्मि। इदं प्रथमतया स्फुटयामि यत् नाहं गङ्गाधरः, अहं तु उमाकान्तोऽस्मि। मन्नाम्नि कान्तपदमस्तीति एतावत् प्रियमित्रैः अभीतम् इत्येव चिन्तयन्तु भवन्तः। एतस्मिन् सदसि समवेताः भ्रातरः भगिन्यश्च दिनद्वयव्यापिनी राष्ट्रस्तरीया संगोष्ठी अचिरादेव समाप्तिमेष्यतीति सूचना दत्ता। प्रायः मम वचांसि अन्ते भवन्तीति अहं विचार्य तानि वदेयम्, नो चेत् अन्तिमं वाक्यमेव असङ्गतं स्यात्। प्रायः द्वयोरपि दिनयोः साहित्यविषये बहूक्तं विद्वद्भिः बहुश्रुतं च भवद्भिः इति अहं चिन्तयामि। तेषां भाषणे यद्यन्निरूपितं तत् किमपि अहं न जानामि। अहं तु इदं प्रथमतया तानेव विषयान् अधिकृत्य यदि ब्रूयां तर्हि भवतां मनसि तत्र उत्साहः न स्यात्, अरुचिः स्यात्। इमे विषयाः प्रातरारभ्य श्रुताः, पुनः त एव येभिरपि कथ्यन्ते, कथं तत्र शृण्मः इति। तस्मात् विषयान्तरं कृत्वा अहं वक्तुकामोऽस्मि। यद्यपि इमे राघवेन्द्रभट्टमहोदयाः मन्मित्राण्येव, तत्र सन्देहो नास्ति, परन्तु इह सदसि माम् आहूय भाययितुं प्रयतन्ते इति मया न चिन्तितमेव पूर्वम्। मम तु एकैव भार्या वर्तते, सा अत्यं प्रियतमा अस्ति, सुनन्दा नाम्नि। तिस्रः पत्न्यः इति तथा शब्दः प्रयोगः कृतः। पत्नी तु एकैव भवति। यदि भार्याः तिस्रः भवन्ति चेदपि पत्नी तु एकैव भवति। तिस्रः अपि पत्न्यः केवलं दशरथस्य, न अन्यस्य पुरुषस्य। दशरथस्य परं केवलं तिस्रो भार्याः, तिस्रः पत्न्यः आसन्। यथा कौसल्यायाः पत्नीस्थानमासीत् तथा कैकेय्याः अपि आसीदेव।
तथा रामायणे तत्र प्रमाणं दृश्यते। अस्तु, परन्तु तिस्रः पत्न्यः अस्य वर्तन्ते इति रूपणं कृतं। रूपं तु तादृशं नास्ति खलु मम। एकैव भार्या मां सहते इति आश्चर्यावहो विषयः। एकापि सा मां सहते खलु इति। अतः अन्वेषयामि इति परिहासाय उक्तं। मम भार्याः कुत्र वर्तन्ते इति अहम् अन्वेषयामि, तावदेव। तत्र गवेषये अहमिति परिहासाय उक्तम्। अस्तु, प्ररोचनावाक्यमिति स्वीक्रियताम्। यथा शास्त्रे अर्थवादः इति वर्तते तथा अर्थवादः, परमर्थवादः यथार्थवादो भवेत्। यथार्थवादस्तु न इति अहं स्पष्टयामि। स्फटिकस्फुटमेतत् मम व्यक्तित्वं तु तादृशं नास्ति इति, परन्तु तेषां सौहार्दं तादृशं वर्तते। तत्र किं कारणं स्यात् इति मया बहुवालोचितम्। एतेषां राघवेन्द्रभट्टमहोदयानां सौमनस्ये किं प्रयोजकमिति अहं प्रतिक्षणमेव चिन्तयन् अत्र आसम्। तदानीं तु उत्तरं लब्धम्। एतैः साहितीतन्त्रं पाठ्यते। साहित्यम् इति एक एव अर्थः। साहित्यशास्त्रं पूर्वमधीतवेतैः, अधीतं च शास्त्रम् अधुना तु एते इह अध्यापयन्ति इति। तर्हि साहित्यं नाम किम्? तत्तु अवश्यम् अस्माभिः सर्वत्र प्रकटनीयमेव। काव्यमीमांसा इति शब्दस्तु शास्त्रे प्रसिद्ध एव। काव्यानां तत्र मीमांसा पूजितविचारः क्रियते, तस्मात् काव्यमीमांसा इति। तत्र पण्डितप्रवरेण राजशेखरेण अयं शब्दः सगर्वं तत्र विनियुक्तः, काव्यमीमांसा इति। तस्मात् काव्यमीमांसायाः नाम साहित्यशास्त्रमिति। एतच्च नाम अधुना सर्वत्र प्रसिद्धं वर्तते। विश्वस्मिन् विश्वे साहित्यशब्द एव प्रयुज्यते इति आश्चर्यावहो विषयः। तत्र किं कारणं स्यात्? तन्मूलमेव अस्माभिः आलोचनीयमस्ति। काव्यमीमांसायाः साहित्यशास्त्रम् इति व्यवहारः कुतः सम्पन्नः इति। तत्र साहित्यपदं तु दार्शनिकमस्ति, तत्र दर्शनमस्ति। दर्शनम् अन्तः तत्र निगूह्य इदं पदं प्रवर्तते इति। साहित्यशब्दस्य व्युत्पत्तिः अत्र भवद्भिः सर्वैरपि ज्ञायते एव। अथापि तत्र कञ्चन अतिशयम् अहं विदर्शयिषुः अस्मि। सहितयोर्भावः साहित्यम्। सहितौ च शब्दार्थम्। अर्थमुज्झित्वा शब्दः नास्ति। शब्दं त्यक्त्वा अर्थः न प्रसिद्ध्यति। तस्मात् शब्दार्थौ सहितौ इत्येकः अर्थः। सह इतौ इति अन्यः अर्थोऽपि वर्णितः। तत्र कुतः सह इतौ आगतौ इत्यर्थः। वस्तुतः वाचः अर्थानां च भेदो नास्ति, तादात्म्यमेव वर्तते। वागेव अर्थात्मना परिणमते, अर्थश्च वागात्मना पूर्वमासीत्। तस्मात् वागर्थौ उभावपि सह इतौ। यथा तत्र पार्वती परमेश्वरौ सह वर्तेते, तथा वागर्थौ सह इतौ, सह आगतौ, सह स्थितौ च। तयोर्भावः इति वर्तते। भावशब्दः अत्र अवश्यम् अस्माभिरालोचनीयः। भावो नाम कः? उभयोः एक एव भावः। इदानीम् एकस्य उदाहरणार्थं दीयते। बीजं च कारणं भवति, अंकुरं च कार्यं भवति। बीजाङ्कुरयोः कार्यकारणभावः इति। कार्यकारणभावशब्देन तत्र व्यवहारे कृतेपि कार्ये विद्यमानो धर्मः कार्यत्वरूपः, कारणे विद्यमानो धर्मः कारणत्वरूपः। एवञ्च तत्र भेद एव आयातः। कार्यकारणभावः इति एकेन पदेन व्यवहारे कृतेपि स च सम्बन्धः तत्र तादात्म्यरूपो न भवत्येव। कार्यत्वमन्यत् कार्यता निरूपकं च भवति कारणम्।
एवञ्च एकेन पदेन व्यवह्रियते सम्बन्धश्च द्विमुखः भवति तत्र अत्र सहितयोः शब्दार्थयोर्यः भावो वर्तते सः एक एव वर्तते अयञ्च एकः भावः किं रूपः इति चेत् साहित्यरूपः साहित्यम् एकः भावः इति तर्हि साहित्यं नाम किम् हितेन सहितौ सहितौ सह इतौ यद्यपि वस्तुदृष्ट्या आलोच्यमाने शब्दार्थौ सह इतौ सह आगतौ सह गतौ च सह स्थितौ च प्रत्यर्थकाः धातवः नानार्थकाः भवन्ति इति कृत्वा सर्वत्र तथा अनुसन्धानं कर्तुं शक्यते सहितौ सह इतौ परन्तु वस्तुतः आलोच्यमाने यदा काव्यं सम्यक् अवलोक्यते भाषा यदि सम्यक् ज्ञायते वाक्तत्वं यदि अन्ततः परिशील्यते तदानीं किं जातं सहितौ शब्दार्थौ शब्दश्च अर्थश्च सहितौ हितेन सहितौ शब्दः अर्थाय किं हितं विधत्ते अर्थश्च शब्दाय किं हितं विधत्ते इत्यालोचनीयं तदर्थमेव इदं शास्त्रं प्रवर्तते तदर्थमेव अन्ततो गत्वा अस्माभिः किं निश्चीयते यत् आत्यन्तिकं दर्शनम् अस्ति साहित्यशास्त्रे तत् विश्वस्मै उपकाराय भवति विश्वस्य उपकारकं तत् विश्वस्मै हितं विधत्ते तत्रैव अस्माकं प्रवृत्तिः ऋषीणां दर्शनं तदेव वर्तते तत्तु अस्माभिः परिशीलनीयमस्ति प्रकारः यः कोऽपि अस्तु भाषा या काप्यस्तु काव्यं यत्किञ्चिदस्तु परन्तु अयं भावः आवश्यकः विश्वस्मिन् विश्वे अयमेव भावः प्रशस्यते पूज्यते च परस्परहितकारित्वं यदस्ति तत् साहित्यस्य मर्म क्षमां प्रयाचे मम आरोग्यं समीचीनं नास्ति इति मध्ये मध्ये जलम् अहं पिबामि मया अन्तिमं वाक्यं किं प्रयुक्तं जलपानात् प्राक् कश्चिद्वा काचिद्वा स्मारयतु किञ्चित् पदं मया अन्ते प्रयुक्तं तदावश्यकम् अहं तु स्मरामि कृपया कृपया ज्ञापयन्तु अस्तु न ज्ञापयन्ति चेदपि तत्र बाधा नास्ति इतः परं मम वचनानि कथं श्रोतव्यानि इति तत्र सूचनां ददामि किमपि पदमस्तु यः कोऽपि शब्दः मया प्रयुज्यतां नाम सः भवद्भिः न विस्मर्तव्यः तत्र कारणमस्ति विश्वस्य यत् हितं साहित्ये आहितं तदेव मया अन्तिमशब्देन सूचितं तत् साहित्यस्य मर्म इति तदावश्यकं मर्म इति साहित्यस्य तदेव मर्म इति इदानीं शब्दार्थयोः चैतन्यम् अस्ति वा न वा इति पूर्वं विचार्यताम् शब्दस्य चैतन्यम् अस्ति इति केचित् सूक्ष्मदृष्टयः महर्षयः वर्णयन्ति शब्दो नाम चेतनं द्रव्यम् इति प्रतिपादयन्ति तस्मात् तेषां मते शब्द एव देवता शब्द एव देवता शब्दादतिरिक्ता अन्या देवता नास्त्येव शब्द एव देवता अग्नये स्वाहा इति श्रुतिरस्ति चेत् अग्नये इति चतुर्थ्यन्तं पदमेव देवता देवता नाम महाचैतन्यं महच्चैतन्यं तत् तर्हि शब्दः तेषां मते न अचेतनः महाचेतनः लोके तु अस्माभिः कथं ज्ञायते शब्दः जडः इति एवं शब्दप्रतिपाद्यः अर्थोऽपि जडः इदानीं किञ्चित् वाक्यं प्रयुज्यते चेत् इदं पुस्तकम् इति वाक्यं प्रयुज्यते मया पुस्तकम् इदं पुस्तकमिति आनुपूर्वी विशिष्टः शब्दः शब्दसमुदायो वा जड एव एवं तत्र तेन वाक्येन प्रतीयमानं वस्तु पुस्तकरूपं तदपि जडमेव जडयोः हितविचारः को वा अत्र प्रसजति इति चिन्त्यताम् चेतनम् उपकर्तुमेव यदा प्रयतामहे तदानीमेव तत्र हितविचारः अस्मै हितं तस्मै हितं
एवं क्रमेण तत्र व्यवस्था वर्तते। मातापितरौ बालाय हितम् उपदिशन्ति खलु, बालस्य हितमेव ते तदा आलोचयन्ति उपदिशन्ति च। बालः चेतनः, मातापितरौ चेतनं, तस्मात् चेतनयोर्मध्ये एव सहितता भवति। सहितता कयोर्मध्ये भवति? चेतनयोर्मध्ये भवति। तर्हि अचेतनयोः शब्दार्थयोर्मध्ये सहितता कथम् अस्माभिरालोचयितुं शक्यते इति चेत् अत्रापि दर्शनमस्ति। ऋषीणां दर्शनम् अत्यन्तं सूक्ष्मं वर्तते। काव्यार्थः कदापि जडो न भवति, महान् चेतनः। काव्यकर्तॄणां कवीनां काव्यमीमांसकानां च इदं दर्शनं। लोके लौकिकः अर्थः जडः स्यात्, काव्यार्थस्तु जडः न भवत्येव चेतनः। तस्मादेव सर्वदा सर्वान् प्रेरयति काव्यम्। यदि अत्यन्तं तत् काव्यार्थः जडो भवेत् तर्हि तस्य प्रेरकत्वं कथं स्यात्? आचार्यः प्रेरयति शालायां, गृहे पिता प्रेरयति, एवं बहिः राज्ये राजा प्रेरयति। इमे त्रयः नायकाः सन्तः सर्वान् प्रेरयन्ति इति अस्माभिः प्रत्यहम् अनुभूयते। यथा राजा प्रेरयति तथा काव्यं, यथा पिता प्रेरयति तथा काव्यं प्रेरयति। यथा शालायां तत्र प्रांशुपालः, प्रांशु स्थित्वा यः पालयति सः प्रांशुपालः यथा प्रेरयति तथा काव्यं प्रेरयति। तदानीं किमायातम्? अर्थात्मा चेतन एव, परं तच्च चैतन्यम् एतादृशं तु न भवति। तत्र वैलक्षण्यमस्ति। भारतीयमेव इदमपि दर्शनम्। अचेतनं नाम वस्तु नास्त्येव। सर्वं हि ब्रह्म, ब्रह्मव्यतिरिक्तं नास्ति इत्युक्तौ किमायातं? जड एव नास्ति इति। एतस्मिन् प्रपञ्चे चेतनमेव, अतः चेतनप्रायं चेतनमयम् इदं जगत् इत्युक्तौ अचेतनं कुत्र वर्तते? तस्मात् यस्य कस्यचित् हितसंरक्षणेन विश्वस्य हितमेव संरक्षितं भवति। एकं पदं जीवति चेत् एका संस्कृतिर्जीवति, एकः अर्थः अनुवर्तेत चेत् विश्वमेव अनुवर्तते इति अस्माकं धारणा वर्तते। तस्मात् शब्दः अर्थस्य हितं विधत्ते, अर्थः शब्दस्य हितं विधत्ते इत्यतो हेतोः सहितौ। सहितयोर्भावः साहित्यं। भावश्च एक एव, भावश्च एक एव, समान एव वर्तते। अर्थे हितभावना या वर्तते, शब्दविषयिणी हितभावना, सा शब्दे विद्यमानायाः तत्र अर्थहितभावनायाः अपेक्षया भिन्ना न भवत्येव। तस्मात् वागर्थयोः प्राचीनं दाम्पत्यमस्ति। वाक्पत्नी, पत्नी वैदिना, वाक्पत्नी अर्थस्तु पतिः। सर्वदा अर्थं पतिम् अनुसरन्ती पत्नी अर्थस्य हितं विधत्ते। अत एव कान्ता संमिततया उपदेशयुजे इति आचार्यस्य मम्मटस्य महती सूक्तिरेषा। प्राचीना सूक्तिरिति तत्र उदासभावः न क्रियताम्। प्रत्यहं मन्त्रवत् इयं कारिका पठनीया अस्ति। कान्ता संमिततया इति उपदेशयुजे, तथा उपदेशं करोति। हितविधायिनी कथमस्ति सा सूक्तिः इति तत्र भवन्तः चिन्तयन्तु। हितविधायित्वं तादृशं वर्तते वाचि एवं अर्थे च। अतः सहितयोर्भावः साहित्यम्। अयं च भावः किं रूपः इति चेत् सौहार्दरूपः, सौमनस्य रूपः। तत्र तु बहुविधं व्याख्यानं कर्तुं शक्यते। यस्मिन् यस्मिन् प्रसंगे या या भावना आवश्यकी, या च भावना रसपर्यवसायिनी भवति, सा सर्वापि भावना अथवा भावः। पुल्लिङ्गशब्देन यदि व्यवहारः तर्हि भावः, नो चेत् भावना इति।
आधुनिकीयं भाषा इति चिन्त्यतां भावना इति तत्र सौकर्यं किञ्चिदस्ति अतिशय वर्तते अचिरादेव ज्ञापयाम्यहं सा भावना अत्र आवश्यकी अतः जगदेव चेतनात्मकं चेत् जगतः उपकारार्थं प्रवर्तमानं साहित्यमपि सचेतनमिति कृत्वा चेतनभूतस्य साहित्यस्य हितविधायित्वं भावः इत्यायातम् हितविधायित्वं कथं केन प्रकारेण इत्युक्तौ मम्मटाचार्यस्य सूक्तिः अस्माभिः इदानीम् आकलिता कान्तासंमिततया उपदेशयुचे इति साहित्यशास्त्रस्य मर्म एतत् परं सा स्थितिः अधुना समाजे जागर्ति वा इति अस्माभिः किञ्चित् आलोचनीयम् तदानीमेव तत्र संगोष्ठ्याः उद्दिष्टं समाप्तं भवति समाप्तम् इत्युक्तौ सम्यक् आप्तं भवति इति सम्प्रति समाजः कथमस्ति इति कः प्रष्टव्यः यदि वयमेव पृष्टाः तर्हि वयं यथाकामम् उत्तरं दद्मः कश्चित् वदति समाजः पूर्वं यथा आसीत् तथैव वर्तते इति अन्यः कश्चित् ब्रूयात् पूर्वं तु समीचीना स्थितिरासीत् अधुना समाजे क्लेश एव वर्तते सर्वत्र भयं व्यागर्ति अत्र हितं किञ्चिदपि नास्ति इति केचित् अभिप्रायं प्रकाशयेयुः साम्प्रतिकसमाजः कथमस्ति इति भविष्यन्ती सन्ततिः प्रष्टव्या सा सन्ततिः किमुत्तरं दद्यादिति अस्माभिः अधुना अभ्यूहितुं शक्यते अतः अयम् अभ्यूहप्रकारः बहुधा भवति अस्माकं भावना यादृशी वर्तते अस्माकं जीवनं कथं निष्पद्यते वयं लोकयात्रां कथं निर्वहामः इति दृष्ट्या अस्माकम् उत्तरं भवति तावदेव अत एव एतस्मिन् विषये वैमत्यमधिकं भवति साम्प्रतिकी सामाजिकी स्थितिः न समीचीना इति बहवः अभिप्रयन्ति प्रायः ये दुःखम् अनुभवन्ति जीवने ते तथैव कथयन्ति ये च सुखम् अनुभवन्ति ते तथा न कथयेयुः साम्प्रतिकी स्थितिः उत्तमा वर्तते इत्येव ते वदेयुः पूर्वं तु एतादृशं सौकर्यं नासीत् अधुना कियदस्ति सौकर्यं सुखसाधनं कियदस्ति इति ते वदेयुः परन्तु हितविधायित्वमस्ति वा इत्यालोचनीयम् तत्तु सर्वत्र काले समानमेव भवति इदानीम् अस्माकं जीवनमेव वयम् आलोकयामः आत्मावलोकनं कर्तव्यं सर्वैरपि अतः मया कस्यचित् कस्याश्चिद् वा निन्दा क्रियते इति न चिन्त्यतां परन्तु अस्माकं मनोभावः कथमस्ति इति चिन्त्यताम् इदानीं दाम्पत्यं तु आगतं किञ्चित् रूपकत्वेन वागर्थयोः दाम्पत्यं तच्च दाम्पत्यं कथमासीत् पार्वती परमेश्वरयोः दाम्पत्यमिव आसीत् इति कालिदासस्य दर्शनं श्लोकं स्मरन्ति खलु रघुवंशस्य अयम् आदिमश्लोकः तदालोचनीयं न केवलं रघोर्वंशः मनुष्याणां सर्वेषां वंशः तत्र काव्यात्मना निबद्धो वर्तते वंशः कथं तत्र भविष्यति काले उन्नेयः इत्येव कालिदासस्य दर्शनं वर्तते वंशस्तु वर्धनीयश्चेत् अनुवर्तनीयश्चेत् दाम्पत्यं कीदृशं स्यात् अते वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ कथमस्ति अनुभूयतां लोके यः गायत्री मन्त्रो वर्तते सः सर्वैः विस्मर्यतां नाम तथापि बाधकं नास्ति यद्ययं श्लोकः जीवति पुनः गायत्री उज्जीविता भवति तत्र सन्देहो नास्ति तादृशं काव्य रोमाञ्चम् अनुभवामि निदर्शयामि च न अभिनयामि साक्षात् रोमाञ्चः अत्र अनुभूयते कालिदासस्य दर्शनं तादृशं वर्तते दाम्पत्यं यदि सम्यक् भवति तदानीं तु वंशः समुच्छ्रायं लभते इति तु सिद्धम् सूर्यवंशः कथम् आसीत् परम् अन्ते कुत्र पर्यवसन्ना इत्यपि आलोचनीयम् कालिदासः तमपि वर्णयितुं न विस्मरति
उच्छ्रायं यथा वर्णयति तथा वंशस्य तस्य अनभ्युदयमपि वर्णयत्येव। प्रकृतिस्तु तथा वर्तते इति ज्ञापनमेव तस्य उद्दिष्टमस्ति। अस्तु, साहित्यं हितविधायित्वं कथम् इति तु आलोचनीयं। प्रकृतो विषयः समयः अपगच्छति चेत् सूचना दीयताम्। एवं तत्र सावधान मनसा श्रूयते इत्युक्तौ स्फूर्तिस्तु अधिका जायते। तदानीम् अहं कालं विस्मरामि, परन्तु कालः अस्मान् न विस्मरति खलु। तस्मात् कृपया सूचना दीयताम्। दाम्पत्यं तयोः पार्वतीपरमेश्वरयोः कथमासीत् इत्यालोचनीयम्। परमेश्वरस्य अयं महिमा, सः अर्धनारीश्वरः इति। परमेश्वरस्य वामार्धं पार्वती, दक्षिणार्धं तु स्वयं परमेश्वरः। तत्रापि वैशिष्ट्यमस्ति। इदानीं वामार्धमिति काचन रेखा तत्र निर्देष्टुं शक्यते वा? अस्माकं तु चित्रणं तादृशं वर्तते। अस्माकं व्युत्पत्तिः तादृशी वर्तते। अर्धमित्युक्तौ मध्ये रेखा अस्माभिर्विन्यस्यते। इतः अस्मिन् पार्श्वे नाम वामपार्श्वे पार्वती, इतः दक्षिणपार्श्वे परमेश्वरः इति। तथा नास्ति। प्रत्येकस्मिन् परमाणावपि कश्चन भागः वामो भवति, अन्यः कश्चन दक्षिणभागः। पार्श्वभेदस्तु सम्भवत्येव। मूर्तिमती द्रव्ये पार्श्वभेदस्तु सम्भवत्येव। तदानीं प्रत्येकस्मिन् अणावपि वामभागः भवति चेत् सा पार्वत्येव, दक्षिणभागः भवति चेत् सः परमेश्वर एव भवति इति। तदानीं किं जातं? पार्वती परमेश्वराभ्याम् एकं वस्तु भवति इत्याजातम्। दाम्पत्यं कथमासीत् चिन्त्यताम्। द्वाभ्याम् एकं भवति। इदानीं तु अस्माकं प्रादेशिकभाषायाम् उच्यते नाविब्बरु ನನಗೊಬ್ಬ ಅಥವಾ ಒಬ್ಬಳು ಅಂತ. तत्र तु तस्याः तत्र प्रथायाः स्वरूपमेव अन्यादृशम्। दम्पती तु द्वौ स्तः, ताभ्यां तत्र सन्ततिः एका संवृत्ता इति। तथा न, उभाभ्यां तत्र भार्याभर्तृभ्याम् एकमेव दाम्पत्यम्, एकमेव जीवनम्। पार्वती परमेश्वरयोः दाम्पत्यं तथा आसीत्। कालिदासस्य काव्यमपि तथैव। पार्वती परमेश्वरयोः दाम्पत्यमिव वागर्थयोः तत्र प्रतिपत्तिः तथा वर्तते। प्रतिपत्तिशब्दः अस्माभिरालोचनीयः। प्रतिपत्तिर्नाम विस्रम्भः, विश्वासः। इदानीं चिन्तयन्तु, कियन्तः सन्ति लोके भर्तारः, कियत्यश्च सन्ति भार्याः। भार्या भर्तारं विश्वसिति वा? भर्ता भार्यायां विश्रब्धो वा? विश्रब्धश्चेदपि कियत् विश्रब्धः चिन्त्यताम्। तदानीम् अस्माकं जीवने समाजे यानि दाम्पत्यानि सन्ति तत्र एक एव भावो वर्तते इति निर्णयः। एक एव भावो वर्तते इति निर्णय एव नास्ति। भार्यायाः भावः अन्यः, भर्तुः भावः अन्यः। प्राचीनकाले एवम् आसीत्। आधुनिककाले, साम्प्रतिककाले किमस्ति? सर्वापि भार्याः इदानीं स्वतन्त्राः संवृत्ताः। महान् प्रमोदः। अत्र भर्सनं न क्रियते। स्वतन्त्राः संवृत्ताः, स्वयं धनम् अर्जयन्ति, गृहमागत्य समं भागं प्राप्नुवन्ति च। समं भागं प्राप्नुवन्ति। पूर्वं तु भार्याः समग्रं वस्तु प्राप्नुवन्ति, अधुना समं भागं प्राप्नुवन्ति इति एषा स्थितिरायाता। दुःखस्य स्थानं खलु। सम्पूर्णं वस्तु प्राप्यते स्म स्त्रीभिः पूर्वम्। इदानीं तु एकः समानो भागः प्राप्यते। इदानीं केषां वा हानिर्जाता। भागप्राप्त्या नार्यः वञ्चिताः। पूर्वं तु पूर्णं वस्तु तदधीनमेव आसीत्। दाम्पत्यं किमधीनं? भार्याधीनमासीत्। वंशे कस्याः प्रभावः भवति? भार्यायाः प्रभावो भवति। एवमेव काव्ये
कस्य कस्याः प्रभावः इति चिन्त्यताम्। अत्रैव काव्यदर्शनमस्ति। अन्तिमं पदम् सम्यक्। इदानीं सम्यक् शृण्वन्ति इति सिद्धम्। अहं सम्यगेव वदामि, अति न बहु वदामि, संक्षिप्य वदामि। अस्तु, इदमेव काव्यस्य दर्शनम् इति। तस्मात् शब्दार्थयोः गाढा गूढा च या मैत्री आसीत् सा मैत्री जीवनेऽप्यासीत्। जीवने च भार्या तत्र पतिपत्न्योर्मध्ये यादृशी गाढा गूढा च मैत्री आसीत् सा काव्येऽप्यासीत्। तस्मात् अपारे काव्य संसारे इति रूपणं कृतम्। काव्यं कथं संसारः? अपारे काव्य संसारे अस्य अर्थतः संसारस्य पारमस्ति। काव्य संसारस्य पारमेव नास्ति। कविरेकः प्रजापतिः स एव स्रष्टा भवति इति। तस्मात् अधुना साम्प्रतिक समाजे भागः लभ्यते न पूर्णम्। तस्मात् सर्वेप्यपूर्णाः जाताः। भार्याः भर्तारः एवं पुत्राः पुत्र्यश्च सर्वेपि अपूर्णाः जाताः। भागं लब्ध्वा सर्वे विभक्ताः वर्तन्ते, न भक्ताः। सर्वे विभक्ताः भवन्ति इति कृत्वा इदानीमेव साहित्यम् अत्यन्तम् आवश्यकम्। यदा तु समाजस्य स्थितिरेव समीचीना आसीत् तदानीं साहित्यमस्तु वा मा वा, साहित्यं तु समाजे आसीत्। अधुना तु साहित्यमेव नास्ति। अत्र बहूनि उदाहरणानि न दीयन्ते। इदानीम् अस्माकं तु कथं वर्तते? इदानीं श्रद्धा कुत्र वर्तते? मम श्रद्धा मम मोबैल् मध्ये वर्तते, मम भार्यायां नास्ति, मम पुत्रेषु न विद्यते। गृहे भार्या भवति, पुत्राश्च भवन्ति, अथापि सः मोबैल् एवं तत्र लिखति, मोबैल् मध्ये लिखति। मायालिपिः खलु मोबैल् मध्ये वर्तते। एवं तत्र अङ्कनं क्रियते, तावता सर्वं प्रदर्श्यते, किं लिखितमित्यपि ज्ञातुं न शक्यते। केवलम् अङ्गुल्यग्रेण किञ्चित् अङ्क्यते, तावदेव तत्र सा भवति। यन्त्रे या प्रीतिरस्ति सा प्रीतिः मन्त्रे नास्ति, सा प्रीतिः मनुष्ये नास्ति। चेतनाः सन्तः यदि एवं व्यवहरन्ति, एवं समुदाचरन्ति, किं शोभते? न शोभते। तस्मात् इदानीम् आवश्यकं किमिति चेत् समस्या या कापि भवतु, सर्वस्याः समस्यायाः उत्तरमस्त्येव, परिहारश्च भवत्येव। परिहारः कुतः भवति? अन्ततः भवति, अन्ततः भवति। तस्मात् साहित्यस्य भूमिः का? काव्यस्य हृदयं भूमिः, शास्त्राणां भूमिः का? बुद्धिः शास्त्राणां भूमिः। बुद्धिस्तु तर्कं प्रकाशयति, प्रमाणपद्धतिम् आविष्करोति, एवञ्च विश्लेषणं करोति। हृदयं किं करोति? भावप्रपञ्चं निर्माति। भावप्रपञ्चे प्रधानभूतो भावः हितविधायित्वम्। स्वहितं सः न चिन्तयेत्। यः कोऽपि चेतनः परहितं सः विदध्यात्। हितविधायित्वमेव तत्र मुख्यो भावः इति कृत्वा इदानीम् आदर्शः अवलोक्यते। अस्माभिः आदर्शः कुतः अवलोक्यते? मम मुखं कथमस्ति इति द्रष्टुम् अहम् आदर्शं पश्यामि। वस्तुतः आदर्शः भावनीयः, न केवलं दर्शनीयः। मुखं दृष्ट्वा तत्र तु एवं श्मश्रुः एवम् आगता इति कृत्वा तत्र परिष्कारं करोमि, तावदेव। यदि मनः एव मुकुरायते तर्हि किं भवेत्? मनसि किम् अहितमस्ति, किं हितमाधेयम् इत्यादिकं तु दृश्यते खलु। अतः मनोमुकुरे, तथा प्रयोगः बहुषु काव्येषु वर्तते। मनोमुकुरे इति। मनः मुकुरायते, हृदयं भूमिरिव भवति। उक्तानां सर्वेषां बीजानां प्ररोहार्थं भूमिः आधारः भवति। अतः हृदयं भूमिर्भवति, मनश्च मुकुरायते। साहित्यसंस्कारात्। साहित्ये आहितः संस्कारः हितविधायित्वं बहु सूक्ष्ममस्ति। तत्र किं कस्मै हितम् इति तु शास्त्रतः अस्माभिः निश्चयमस्ति। प्रायः बालाः यदा वार्यन्ते तदा ते रुष्टाः भवन्ति। कुतः? मातापितरौ एवं वारयतः खलु, मम अत्यन्तमिष्टमासीत्, एतत् प्राप्तव्यमिति।
परन्तु बालो न जानीयात्, न जानीयात्। एतत्तु प्रियं भाति परं न हितम्। यद्यत् प्रियं तत्सर्वं हितमिति न, परन्तु यद्यद् हितं तत् प्रियमेव भवेत्। अतः पार्वती परमेश्वरयोः यत् गूढं गाढं च दाम्पत्यमस्ति, तदिव वागर्थयोः दाम्पत्यमेव साहित्यं। तच्च साहित्यं विश्वस्य अत्यन्तमुपकारमिति कृत्वा ये साहितीतन्त्रे निष्णाताः तेषां हृदयमपि भूमिरिव भवतु, तेषां मनः मुकुरायताम्, एवञ्च सौहार्दभावः सर्वत्र वरीवर्तु इत्याशास्य मदीयात् भाषणात् विरमामि। नमस्कारः। आचार्येभ्यः धन्यवादः। इदानीं विदुषां सम्माननकार्यक्रमः। अतः प्राचार्यान् निवेदये। स्यूतं प्रमाणपत्रं फलानि राघवेन्द्रभट्टान् प्रार्थये फलानि दत्त्वा सम्माननं कुर्वन्तु इति। संयोजकान् प्रार्थये प्रमाणपत्रं दत्त्वा सभाध्यक्षान् आचार्यान् हंसदरजावर्यान् प्रार्थये अध्यक्षपणित्या अनुगृह्णन्तु इति। यं शैवासमुपासते शिवेति ब्रह्मीति वेदान्तिनो बौद्धा बोधयते प्रमाणपटवः कर्तेति नैयायिकाः अर्हन्नित्यथ जैन शासनरता कर्मेति मीमांसकाः सोऽयं वो विदधातु वाञ्छितफलं त्रैलोक्यनाथो हरिः शारदा शारदां भोजा वदना वदनाम्बुजे सर्वदा सर्वदास्माकं सन्निधिं क्रियात् सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। श्रीराम जय राम जय जय राम, श्रीराम जय राम जय जय राम, श्रीराम जय राम जय जय राम। मान्याः अस्मत् सौभाग्यात् सम्प्राप्ताः तत्रस्यास्य मुख्यवक्तारः विश्वविश्रुताः विद्वांसः न्यायादिशास्त्रपारगाः आचार्याः उमाकान्त भट्ट पादाः तथैव सौभाग्यात् सम्प्राप्ताः परिसरस्यास्य पूर्वप्राचार्याः श्रद्धेयाः श्रीमत्यः राधाजी महोदयाः कार्यक्रमस्यास्य समन्वयकाः विद्वांसः साहित्य विद्याशाखायाः अध्यक्षाः आचार्याः राघवेन्द्र भट्ट महोदयाः संयोजकाः कोम्पेल्ली वर्याः श्रीकर महोदयाः उमा महेश्वर महोदयाः सभायामस्यां राराज्यमानाः अस्मद्बान्धवाः विद्वांसः
प्रेयांसः छात्राः छात्र्यः कंप्यूटर विशेषज्ञाः अस्मत् सहायकाः अहर्निशं सहायकं कुर्वाणाः श्री रवीश महोदयाः सुश्री संयुक्ताजी महोदयाः अन्ये श्रोतारः अत्यन्तं सौभाग्यस्य अयमवसरः यतः सतां सद्भिः संगः कथमपि हि पूर्णेन भवति। अत्र अस्माकं कार्यक्रमेस्मिन् एवं भूताः विद्वांसः विश्वविश्रुताः तपस्विनः अस्माभिः सम्प्राप्ताः इति अस्माकं सौभाग्यं नात्र सन्देहः। अत्र वस्तुतः ह्यः अपि मया प्रोक्तं नाहं साहित्यिकः ज्योतिषच्छात्रोऽहम्। तत्र किन्तु यत्किमपि शास्त्रमस्ति तत् सर्वं साहित्यमयमेव, साहित्यं विना नान्यागतिः कुत्रापि, काव्यशास्त्रं विना नान्यागतिः। अस्माकं ज्योतिषशास्त्रं, गणितशास्त्रं, कालशास्त्रं, खगोलशास्त्रम् अस्ति। प्रतीयते नात्र साहित्यमस्ति। साहित्यात् भिन्नं शास्त्रमिदं, किन्तु अत्रापि साहित्यमयं ज्ञानमेव अस्ति। साहित्यं विना गणितमपि अस्माकम् आचार्यैः गणितमपि नोक्तं विना साहित्यं। भास्कराचार्यस्य सिद्धांत शिरोमणिः खगोलशास्त्रम् अस्ति। तत्र सर्वत्रैव साहित्यं दृश्यत एव। मंगलाचरणे अस्ति, ग्रंथस्य मंगलाचरणे जयति जगति गूढ़ानंधकारे पदार्थान जनघन घृणयायम व्यंजयन्नात्मभाभिः। एवं सर्वत्रैव काव्यमेव अस्ति। लीलावती ग्रंथे आदावेव प्रीतिं भक्तजनस्य योजयते विघ्नं विनिघ्नं स्मृतस्तं वृंदारक वृंदबंदित पदम नत्वा मतंगाननम पाटीं सद्गणितस्य वच्मि चतुर प्रीति प्रदां प्रस्फुटां संक्षिप्ताक्षर कोमलामल पदेर्लालित्य लीलावतीम्। गणिते अपि गणितमपि तथा वक्ति तथा प्रतिपादयति। अस्माकम् आचार्याः साहित्यमयं गणितं प्रतिपादयति। पाटीं सद्गणितस्य वच्मि चतुर प्रीतिप्रदां प्रस्फुटां संक्षिप्ताक्षर कोमलामल पदैर्लालित्य लीलावतीम्। लालित्य लीलावतीम्। तत्र संपूर्णः ग्रन्थः लीलावती नाम एव तथा माने गणितम् अस्ति किन्तु नाम अस्ति लीलावती। लीलया एव तत्सर्वं तत्र सर्वं गणितं कथितम् अस्माकम् आचार्यैः। योगः वियोगः जोड़ घटा योगः माइनस प्लस एतत् सर्वं श्लोकमयमेव छन्दोबद्धं काव्यमयम् अस्ति। सामान्यतया भवद्भिः सर्वैरपि ज्ञायते यत् प्लस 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 भवति, माइनस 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 प्लस माइनस माइनस प्लस भवति। यदि धनात्मक अंकस्य धनात्मक अंकेन सह गुणनं क्रियते तदा धनात्मक अंकः जायते। ऋणात्मक अंकस्य ऋणात्मक अंकेन सह यदि गुणनं क्रियते तदापि धनात्मकः अंकः एव जायते इति। प्लस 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 माइनस माइनस प्लस, किंतु माइनस प्लस किं भवति? ऋणं जायते। तत्र कुतः आगतम्? अस्माकं शास्त्रादेव तत्र प्रतिपादितं।
स्वयोरस्वयोः स्वं बधस्वरणघाते स्वयोः अश्वयोः स्वयोः धनयोः धनात्मक अंकयोः यदि गुणनं क्रियते तदा स्वं धनात्मक अंकः जायते। स्वयोः अस्वयोः अस्वयोः अधनात्मकयोः ऋणात्मकयोः अंकयोः यदि गुणनं क्रियते तदा तत्र धनात्मकः एव अंकः जायते। किन्तु धनर्णयोः तु ऋणात्मकः जायते अंकः। एवं अस्माकं शास्त्रे समग्रोऽपि ग्रन्थः माने छन्दोमयः काव्यमयः विद्यते। एवं अत्र साहित्यं विना तु नान्यः पन्थाः नान्या गतिः अस्ति कुत्रापि कस्मिंश्चिदपि शास्त्रे। साहित्यं काव्यशास्त्रं तत्र छन्दो माने तत्र गद्यकाव्यं पद्यकाव्यं गद्यमयं काव्यं भवति पद्यमयं भवति चम्पू काव्यं भवति सर्वविधं तु काव्यमेव। एवं तत्र कुत्रापि दृश्यते अस्माकं समग्रेऽपि शास्त्रचये तत्र साहित्यम् अस्त्येव। किन्तु साहित्य शास्त्रम् अधिकृत्य बहु किमपि अहं न वचामि न वक्तुं क्षमः अस्मि इति कृत्वा अस्माकं सौभाग्यं यत् एतादृशाः तत्र अस्माकं मध्ये आदरणीयाः विद्वांसः विश्वविश्रुताः उपलब्धाः अस्माभिः अस्माकं भागधेयमस्ति। तत्र अस्माकं छात्राः अपि पूर्णवन्तः सन्ति। तत् एवं भूतानां विदुषां दर्शनं श्रवणं तेषां इदानीं तैः सह सम्पर्कः इदानीम् अस्माकं जातः इति सौभाग्यम्। एतेषां हृदयेन परिसरपक्षतः कार्यक्रमपक्षतः अहं कार्तज्ञं बिभर्मि। सप्रणम्। निदेक्षकानां कृते धन्यवादः। इदानीं धन्यवादाविष्कृतिं कुर्वन्ति डॉक्टर कोम्पेल्ली विनयकुमारवर्याः। तान् आह्वय। कटाक्षे दयार्द्रां करे ज्ञानमुद्रां कलाभिर्विनिद्रां कलापैः सुभद्रां पुरस्त्रीं विनिद्रां पुरस्तुङ्गभद्रां भजे शारदाम्बामजस्रं मदम्बाम्। जगद्गुरूणां पादारविन्दयोः साष्टाङ्गप्रणामान् समर्प्य सभां नमस्कृत्य अस्याः संगोष्ठ्याः समारोप सत्रे उपविष्टवतः सभाध्यक्षान् आचार्यान् परिसरस्य निदेशकान् हंसधर झा वर्यान् अपि च महतः न्यायशास्त्र विशारदान् साहित्य शास्त्र तत्वज्ञान उमाकांत भट्ट वर्यान् साहित्य विद्याशाखायाः समन्वयकान् आचार्यान् राघवेन्द्र भट्ट वर्यान् अस्य परिसरस्य प्राचार्यचराः आचार्याः राधा वर्याश्च प्रणम्य अस्यां संगोष्ठ्यां भागं गृहीतवतः सर्वान् विविध प्रदेशेभ्यः समागतान् पत्रप्रस्तोतॄन् नत्वा छात्रान् मनसि निधाय सम्प्रति वयम् अस्याः संगोष्ठ्याः अन्तिमसोपाने स्मः। मम कार्यं वर्तते धन्यताविष्कृतिः इति। संगोष्ठ्याः शीर्षकमस्ति संस्कृतकाव्यानि साम्प्रतिकसमाजोपयोगः। इतः पूर्वं साहित्यविद्याशाखया
बह्व्यः संगोष्ठ्यः कृताः अस्माभिः, परन्तु तत्र साहित्यशास्त्रविषयम् अधिकृत्य एव संगोष्ठ्यः चालिताः। एतादृश शीर्षकस्य चयने मूलं निदानं भवन्ति अस्माकं केन्द्रीय संस्कृत विश्वविद्यालयस्य कुलपतयः। महान्तः ते कर्मठाः, महोत्साहाः, महोद्यमाः, प्रशासनदक्षाः अस्माकं कुलपतिवर्याः आचार्याः श्रीनिवासवरखेडिवर्याः। तेषां प्रेरणया एव एतादृशं शीर्षकं अनया विद्याशाखया स्थापितं वर्तते। अतः ते निदानं भवन्ति अस्माकं कुलपतिवर्याः। अतः तेभ्यः कुलपतिवर्येभ्यः, आचार्येभ्यः, कर्मठेभ्यः, श्रीनिवासवरखेडि वर्येभ्यः नमोवाक पुरस्सरं धन्यवादान् समर्पयामः वयम्। यदा संगोष्ठी अनयोः दिनाङ्कयोः भविष्यति इति यदा कुलसचिवानां कृते पत्रं प्रेषितं वर्तते, झटित्येव तैः कुलसचिवैः, आचार्यवर्यैः, मुरलीकृष्णवर्यैः प्रतिस्पन्दः दत्तः वर्तते। भवतां यत्किमपि साहाय्यम् आवश्यकं चेत् पृच्छन्तु इति। तत्तादृशाः वर्तन्ते प्रशासनदक्षाः, शिक्षाशास्त्रकोविदाः, आचार्यवर्याः, गायत्री मुरलीकृष्णवर्याः अस्माकं केन्द्रीय संस्कृत विश्वविद्यालयस्य कुलसचिवाः वर्तन्ते। अतः तेभ्यः अपि नमोवाक पुरस्सरं धन्यवादान् समर्पयामः। समारोहे अतिथयः के भवितुमर्हन्ति इति अस्माभिः महान् विचारः कृतः वर्तते। अनायासेनैव महान्तः विद्वांसः अत्रैव आगमिष्यन्ति इति अस्माभिः श्रुतं। झटित्येव अस्माभिः सम्प्रार्थिताः वर्तन्ते विश्वविश्रुताः। अत्र द्वे सुभाषिते स्मारयामि। साधूनां दर्शनं पुण्यं, तीर्थभूता हि साधवः, तीर्थं फलति कालेन सद्यः साधु समागमः। संसार विषवृक्षस्य द्वे फले अमृतोपमे, काव्यामृत रसास्वादः संगमः सज्जनैः सह। अतः वयं धन्याः, तादृशाः सम्प्राप्ताः अभ्यागताः न्यायशास्त्र विशारदाः साहित्यकाः सहृदयाः वदंवदाः आचार्याः उमाकान्तभट्टवर्याः। तेषां भाषणेन वयम् अत्यन्तम् उपकृताः धन्याः जाताः। तत्तादृशेभ्यः नमोवाक पुरस्सरं धन्यवादान् समर्पयामः। अस्माकं साहित्य विद्याशाखायाः समन्वयकाः आचार्याः राघवेन्द्रभट्टवर्याः यद्यपि वस्तुतः शृङ्गेरी परिसरं परितः स्थितान् विदुषः वयं न जानीमः, अत्र स्थितान् सर्वान् अपि विदुषः राघवेन्द्रभट्टवर्याः सम्यक् जानन्ति। एतादृश्यां संगोष्ठ्यां के आह्वातव्याः, उद्घाटकाः के भवेयुः, के विद्वांसः अत्र वर्तन्ते समीपे, सर्वविधं मार्गदर्शनं दत्वा बहूपकृतवन्तः। ते अनुभवज्ञाः, प्रशासनदक्षाः, कविपुङ्गवाः,
नवीनाः आलङ्कारिकाश्च वर्तन्ते। अतः तत्तादृशेभ्यः आचार्यवर्येभ्यः राघवेन्द्रभट्टवर्येभ्यः नमो वाक्पुरस्सरं धन्यवादान् वयं समर्पयामः। राघवेन्द्रभट्टानां कृते फलानि दत्त्वा वयं निदेशकवर्यान् प्रार्थये राघवेन्द्रभट्टवर्येभ्यः फलानि प्रददतु इति। वस्तुतः अस्याः संगोष्ठ्याः दिनाङ्कनिर्णयः करणीयः इति विषये तावत् महान् क्लेशः अस्माभिः अनुभूतः। यतः अस्माकं परिसरे बहवः कार्यक्रमाः, अपि च विरामदिनेषु एव संगोष्ठी चालनीया इति आदेशः। असकृतु आचार्यवर्याणां निदेशकवर्याणां निकटे अहं बहुवारं कदा भवितुमर्हति छात्राः स्पर्धाः न भवेयुः इत्युक्ते तत्र जातीय राष्ट्रीयस्पर्धाः राज्यस्तरीयस्पर्धाः अतः अस्माकं छात्राः यदा भवन्ति सर्वे तदानीमेव संगोष्ठी चालनीया। अतः एतादृश दिनाङ्कनिर्णये कारणीभूताः भवन्ति अस्माकं परिसरस्य निदेशकवर्याः आचार्याः दैवज्ञाः हंसदर्जावर्याः वर्तन्ते। अतः तेभ्यः नमो वाक्पुरस्सरं वयं धन्यवादान् समर्पयामः। तेभ्यः फलानि दत्त्वा वयम् आदरण्यं प्रकटयामः। राघवेन्द्रभट्टवर्यान् सूचयामि। अस्माकम् आह्वानम् उररीकृत्य बहुदूरा समागताः, यद्यपि वृद्धाः जाताः अस्वस्थाः, अस्मासु स्थितेन वात्सल्येन समागताः वर्तन्ते। परिसरस्य प्राचार्यचराः आचार्यवर्याः मातृमूर्तयः सपथिकाः समागताः वर्तन्ते। अतः ताभ्यः अपि वयं नमो वाक्पुरस्सरं धन्यवादान् समर्पयामः फलानि दत्त्वा। निदेशकवर्यान् सम्प्रार्थये ताभ्यः फलानि दत्त्वा वयं धन्यवादान् समर्पयामः। केन्द्रीय संस्कृत विश्वविद्यालयस्य साहित्य विद्याशाखायाः संकाय प्रमुखाः वर्तन्ते रमाकान्त पाण्डेय महोदयाः। तेषाम् अत्र योगदानमपि वर्तते। अस्माकं विश्वविद्यालये तत् शाखायां यः कोऽपि कार्यक्रमः वा भवतु अत्र संकाय प्रमुखानाम् अत्र योगदानं भवति। अतः तेऽपि कविपुङ्गवाः वर्तन्ते महान्तः। सम्प्रति तेभ्यः अपि नमो वाक्पुरस्सरं धन्यवादान् समर्पयामः। केन्द्रीय संस्कृत विश्वविद्यालयस्य साहित्य विद्याशाखायाः अध्यक्षाः भवन्ति EN राजन् वर्याः। ते विभागाध्यक्षाः भवन्ति। यदा संगोष्ठी अस्ति इति अस्माभिः पत्रं प्रेषितं तैः वस्तुतः अहम् आगन्तुं न पारयामि, परन्तु मार्गदर्शनं ददामि, अपेक्षितं सर्वमपि कथयामि इति एवं दूरवाण्या अस्मान् सूचितवन्तः। अतः तेभ्योऽपि धन्यवादान् वयं समर्पयामः। दिनद्वयव्यापिनी राष्ट्रीयसंगोष्ठी इयं ह्यः प्रातःकाले 10:00 उद्घाटिता वर्तते आचार्यवर्यैः तिरुमलाचार्य कुलकर्णिवर्यैः। आहत्य 6 सत्राणि सञ्जातानि एतावत्पर्यन्तम्। उद्घाटनसत्रं, समापनसमारोहसत्रम् आहत्य 8 सत्राणि सञ्जातानि वर्तन्ते। 6 सत्रेषु 6 अध्यक्षाः वर्तन्ते। तत्र प्रथमसत्रस्य अध्यक्षाः भवन्ति
अस्य परिसरस्य साहित्यविद्याशाखायाः समन्वयकाः आचार्याः राघवेन्द्रभट्टवर्याः द्वितीयसत्रस्य अध्यक्षाः आसन् श्रुतकीर्तिमहोदयाः तृतीयसत्रस्य अध्यक्षाः आसन् अस्य परिसरस्य वेदान्तविद्याशाखायाः गणेश ईश्वरभट्टवर्याः चतुर्थसत्रस्य अध्यक्षाः आसन् राधावर्याः पंचमसत्रस्य अध्यक्षाः शिक्षाशास्त्र विद्याशाखायाः समन्वयकाः आचार्याः बालाजीमहोदयाः षष्ठसत्रस्य अध्यक्षाः आसन् पद्मनाभ मराठे वर्याः एवं एतेभ्यः सर्वेभ्यः अध्यक्षपदं स्वीकृत्य अध्यक्षभाषणेन अनुगृहीतवद्भ्यः सर्वेभ्यः नमो वाकपुरस्सरं धन्यवादान् समर्पयामि। अत्र दिनद्वयव्यापिन्याम् अस्यां संगोष्ठ्याम् आहत्य 16 पत्राणि प्रस्तुतानि। मम अध्यक्षाः तावत् 6 प्रस्तोतारः 16 आहत्य 22 पत्राणि अत्र प्रस्तुतानि वर्तन्ते। यदि अत्र उद्घाटक भाषणं समारोप भाषणं मिलित्वा 24 व्याख्यानानि अस्माकं निदेशकवर्याणां 2 व्याख्याने आहत्य 26 व्याख्यानानि अस्माकं छात्रैः श्रुतानि वर्तन्ते। अत्यन्तं छात्राः लाभान्विताः इति अहं मन्ये। तत्र प्रस्तोतारः 16 एवं वर्तन्ते। डॉक्टर मंजुनाथ भट्टः, डॉक्टर श्रीकरः, डॉक्टर उमामहेश्वर महोदयः, डॉक्टर सूर्य हेब्बार महोदयः, डॉक्टर पल्ला लोकेशः, डॉक्टर रमेश चंद्र बर्मूला, डॉक्टर महेंद्र हेगड़े, डॉक्टर नारायण रायकरः, डॉक्टर अनंतकृष्ण महोदयः, डॉक्टर श्रीमान शरण्यः, डॉक्टर बंगारम्म, श्रीमान गणेश विश्वेश्वर भट्टः, डॉक्टर दयानिधि शर्मा, विश्वनाथ हेगड़े, डॉक्टर विश्वनाथ हेगड़े महोदयः, डॉक्टर चन्नकेशवय्य इत्येवं 16 प्रस्तोतारः वर्तन्ते। तेभ्यः सर्वेभ्योऽपि धन्यवादान् समर्पयामि। अस्माकं साहित्य विद्याशाखायां श्रीकर महोदयः वर्तते। संगोष्ठ्याः प्रथमकार्याद् आरभ्य अत्र पत्रिका निर्माणे, प्रमाणपत्र निर्माणे सर्वस्मिन् कार्ये अपि तस्य हस्तः वर्तते। तस्य योगदानं तावत् महत् वर्तते। तस्य हस्तं विना यत्किमपि कार्यं न जातं। श्रीकरः अतः तथा महान् उत्साही वर्तते। अतः भोजन दापने, पत्रिका निर्माणे, स्यूत आनयने सुचारुतया सञ्चालनमपि कृतवान्। अतः तादृशाय श्रीकरवर्याय धन्यवादान् समर्पयामः। अपि च तस्य श्रीकरमहोदयस्य उत्तरोत्तराभिवृद्धिः भवतु इति वयं कामयामहे। अस्माकं साहित्य विद्याशाखायाः उमामहेश्वर महोदयः अपि सञ्चालनं कृत्वा बहु उपकृतवान्। अतः उमामहेश्वर महोदयाय अपि धन्यवादान् समर्पयामः। शीर्षकं यद् वर्तते, वस्तुतः गतवर्षे अस्माभिः एकं पत्रं प्रेषितं संगोष्ठी चालनीया एतस्मिन् विषये। यद्यपि अस्माकं सर्वेषां चिन्तनम् आसीत् अधुना साम्प्रतिक संस्कृतकाव्यानि साम्प्रतिकसमाजोपयोगः इति शीर्षकस्थापने तावत् निदानं भवन्ति श्रीनिवासमूर्तिमहोदयः। श्रीनिवासमूर्तिमहोदयः एव एवं शीर्षकम् अस्माभिः एव प्रपोजल् प्रेषितम्। अतः
श्रीनिवासमूर्ति महोदयस्यापि धन्यवादान् वयं समर्पयामः। नभसि रविशशिनौ वयं सर्वदा द्रष्टुं न शक्नुमः, परन्तु अस्माकं परिसरे तावत् रविशशिनौ अहोरात्रं कार्यं कुरुतः। अमावास्या एतयोः रविशशिनोः अमावास्या नास्ति, न भवति सङ्गमे एवं पूर्णिमे। एवम् अत्र वस्तुतः अधुना अस्याः संगोष्ठ्याः आह्वानपत्रिका निर्माणे, प्रमाणपत्र निर्माणे तत्र निदानं भवन्ति शशिधर महोदयाः। वस्तुतः प्रमाणपत्र निर्माणे तावत् छात्राणां प्रमाणपत्र निर्माणे एकं दिनं तैः दत्तं वर्तते। श्रीकरः तेषां पार्श्वे उपविश्य प्रातरारभ्य आसायं यावत् तत् प्रमाणपत्रकार्यं साधितं वर्तते। छात्राणां प्रमाणपत्रेषु नाम तत्रैव लिखितं वर्तते, पुनः लेखनीयं नास्ति। बहुकार्यं तैः कृतं वर्तते, अतः तेभ्यः धन्यवादान् समर्पयामः। अपि च रवीशमहोदयः वस्तुतः अधुना साक्षात् प्रत्यक्षप्रसारः भवति इत्युक्ते तत्र निदानं भवन्ति रवीशमहोदयाः, अपि च संयुक्ता महोदया वर्तते। वस्तुतः अत्र कथं भवेत् इत्येतत् सर्वं वक्तुं वस्तुतः अवसरः एव न भवति। एवं संगोष्ठी भवति इति सूचनदानाभ्यन्तरे एव सर्वमहं पश्यामि इति कथयन्ति रवीशमहोदयाः। अहं सर्वं पश्यामि इति वस्तुतः तथा ते कार्यं साधयन्ति तत्तादृशाः। अतः रवीशमहोदयेभ्यः धन्यवादान् समर्पयामः। स्यूतं दत्वा कृपया रवीशमहोदयः आगत्य अस्माकं निदेशकवर्याणां करकमलाभ्यां स्यूतं स्वीकुर्वन्तु इति। तद्वदेव अपि च सांकेतिककार्य निपुणा वर्तते संयुक्ता वर्या। अधुना प्राचार्यान् निदेशकवर्यान् प्रार्थये रवीशवर्याय स्यूतं प्रददतु। वयं करताडनेन रवीशमहोदयेभ्यः धन्यवादान् समर्पयामः। अपि च संयुक्ता वर्तते, सर्वस्मिन् कार्ये सा संयुक्ता एव भवति। तादृशी नाम्ना एव संयुक्ता भवति, अतः तस्यै संयुक्ता वर्यायै स्यूतेन वयं धन्यवादान् प्रकटयामः। अपि च कार्यालयीयाः गुरुराजभट्ट प्रभृतयः अस्मान् सर्वदा उपकुर्वन्ति। यः कोऽपि कार्यक्रमः वा भवतु, वित्तं कथं स्वीकरणीयम् इत्यादिकं मार्गदर्शनं दत्वा सर्वदा अस्मान् प्रोत्साहयन्ति। अतः तेभ्यः कार्यालयीयेभ्यः गुरुराजभट्ट प्रभृतिभ्यः अपि धन्यवादान् समर्पयामः। अपि च एतादृशः कार्यक्रमः सम्पन्नः भवति इत्युक्ते तत्र निदानं भवन्ति छात्राः। अपि च तत्र गणाः निर्मिताः वर्तन्ते। वेदिका निर्माणगणः, आवासव्यवस्थागणः, भोजनपरिवेशनगणः, सांकेतिककार्यकरणगणः, पञ्जीकरणगणः इत्येवं रूपेण गणाः रचिताः वर्तन्ते। तत्तद्गणे विद्यमानाः सर्वेपि छात्राः परिश्रम्य संगोष्ठीं सफलीकुर्वन्तः वर्तन्ते। अतः तेभ्यः सर्वेभ्यः छात्रेभ्यः धन्यवादान् समर्पयामि। यद्यपि गणाः सन्ति,
तेषु गणेषु इतोपि महता उत्साहेन कार्यं साधितवन्तः वर्तन्ते। अवश्यं तेषां छात्राणां नामानि वक्तव्यानि। प्रणवश्छन्दसामिव इतिवत् सर्वेषां छात्राणां प्रणवः भवति प्रणवनाम्ना प्रणवराजः। प्रणवराजः आवासव्यवस्थायां वस्तुतः यः कोऽपि विद्वान् आगच्छति चेत् स्वयं स्वीकृत्य तत्र प्रकोष्ठे तान् तत्र संस्थाप्य पुनरागत्य एवम् इतस्ततः भ्रमन्नेव वर्तते। अतः प्रणवाय तावत् विशिष्य धन्यवादाः अवश्यं समर्पणीयाः। अपि च भावना, दीप्ति, मनस्वी, अमोघ, विवेकानंद, श्रीवत्स, अमोघ, मंजुनाथ प्रभृतयः अपि बहुकार्यं कृत्वा अस्याः संगोष्ठ्याः सफलतायाः कारणीभूताः वर्तन्ते। आहत्य अस्यां संगोष्ठ्यां 670 संख्याकैः छात्रैः पंजीकरणं कृतं, भागः गृहीतः वर्तते। 670 संख्याकाः छात्राः भागम् अग्रहीषुः। ते सर्वेपि अनया संगोष्ठ्या लाभान्विताः इति अहं मन्ये। अतः भवद्भ्यः सर्वेभ्यः छात्रेभ्यः धन्यवादान् समर्पयामि। प्रत्यक्षरूपेण परोक्षरूपेण च ये कार्यं कृतवन्तः तेभ्यः सर्वेभ्यः धन्यवादान् वितीर्य मत्कर्मणः विरमामि। धन्यवादाः। डॉक्टर विनय कुमार कोम्पेल्ली वर्याः अस्याः संगोष्ठ्याः संयोजकाः वर्तन्ते। तेषां कश्चन विशिष्टगुणः इत्युक्ते कार्यं सर्वं कुर्वन्ति, परन्तु मम नाम कुत्रापि मास्तु भोः, इदानीं पत्रिकायां वा भवतु अथवा अत्र वा पश्यतु, मम कृते फलानि मास्तु इति तेषां भावः, तथा समर्पणभावः अस्ति। ते वैयक्तिकप्रयोजनं किमपि न पश्यन्ति, केवलं कार्यं कर्तव्यम्, इदं मदीयकार्यम् इति मत्वा तत्र कश्चन विशिष्टगुणः सः। ते कीर्तिं नेच्छन्ति, केवलं कार्यविषये एव चिन्तयन्ति। अतः तादृशाः वर्तन्ते, विशिष्टाः वर्तन्ते, कार्यक्रमस्य सफलतायाः कारणीभूताः वर्तन्ते। अतः तेषां कृते छात्राणां पक्षतः अध्यापकानां पक्षतः हार्दान् धन्यवादान् समर्पयामि। अतः पुनः एकवारं मम नाम न स्वीकृतवन्तः इति मा वदन्तु। प्रत्यक्षतया परोक्षतया ये सहकृतवन्तः सर्वेभ्यः धन्यवादान् समर्प्य शान्तिमन्त्रेण कार्यक्रमः समाप्यते। ॐ सर्वे